ध्यानम् ध्यायेत्कोटिरविप्रभम् तृणयनम् शीतांशुगङ्गाधरम् दक्षाङ्घ्रिस्थितवामकुञ्चितपदम् शार्दूलचर्माम्बरम् वह्निण्डोलकराभजम् डमरुकम् वामे शिवाम् श्यामलाम् कल्हाराम् जपस्रक्षुकाम् कटिकराम् देवीम् सभेशम् भजे ऊरुन्याससुडोलवह्निसुखभृद्वामम् कराम्भोरुहम् ढक्काच्छाक्षस्रकुत्वलाभयकरम् वामम् पदम् कुञ्चितम् उद्धृत्याधरभूतपृष्ठविलसत् दक्षाङ्घ्रिमर्धाम्बिकम् सामीवस्त्रसुवेणिदृक्कुचभरम् ध्यायेन्नटम् मेळनम् ध्यायेदात्मविमोहसंस्थितपदम् रक्तांशुकम् शङ्करम् किञ्चित् कुञ्चितवामपादमतुलम् व्यालम् बबाहुम् त्रिभिः वामे पौण्ड्रधनुश्च पाशदहनो दक्षे करैश्चाभयम् पौष्पम् मार्गणमङ्कुशम् डमरुकम् बिभ्राणमच्छच्छविम् लम् पृथिव्यात्मने गन्धम् कल्पयामि हम्माकाशात्मने पुष्पम् कल्पयामि यम् वायुवात्मने धूपम् कल्पयामि रम्वह्नात्मने दीपम् कल्पयामि वम् अमृतात्मने अमृतम् कल्पयामि संसर्वात्मने सर्वोपचाराणि कल्पयामि ॐ श्रीशिव श्रीशिवानाथ श्रीमान् श्रीपतिपूजितः शिवङ्करः शिवतरः शिष्टहृष्टः शिवादमः अखण्डानन्दचिद्रूपः परमानन्दताण्डवः अपस्मृजन्यस्तपादः कृत्तिवासाः कृपाकरः कालीवादः प्रियः कालः कालातीतः कलाधरः कालनेता कालहन्ता कालचक्रप्रवर्तकः कालज्ञः कामदः कान्तः कामारिः कामपालकः कल्याणमूर्तिः कल्याणी रमणः कमलेक्षणः कालकण्ठः कालकालः कालकूटविशासनः कृतज्ञः कृतिसारज्ञः कृशानः कृष्णपिङ्गलः करिचर्माम्बरधरः कपालीकलुषापहः कपालमालाभरणः कङ्कालः कलिनाशनः कैलासवासी कामेशः कविः कपटवर्जितः कमनीयः कलानाथशेखरः कम्बुकन्धरः कन्दर्पकोटिसदृशः कपर्दी कमलाननः कराद्यधृतकालाग्निः कदम्बकुसुमारुणः कमनीयनिजानन्दमुद्राञ्चितकराम्बुजः स्फुरड्डमरुनिध्याननिर्जिताम्बोधिनिस्वनः उद्दण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डकाण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृत् कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यप्रमाणज्ञो भ्रमरायितनाट्यकृते वियदादिजगत्स्रष्टा विविधानन्ददायकः विकाररहितो विष्णुर्विराडीशो विराण्मयः विराड्हृदयपद्मस्थो विधिर्विश्वाधिको विभुः वीरभद्रो विशालाक्षो विष्णुबाणो विशाम्पतिः विद्यानिधिर्विरूपाक्षो विश्वयोनिर्वृषध्वजः विरूपो विश्वदिग्व्यापी वीतशोको विरोचनः व्योमकेशो व्योममूर्तिर्व्योमाकारो व्यजाकृतिः व्याघ्रपादप्तृजो व्याघ्रचर्मधृद्व्याधिनाशनः व्याकृतो व्यापृतो व्यापी व्याप्यसाक्षी विशारदः व्यामोहनाशनो व्यासो व्याख्यामुद्रालसत्करः वरदो वामनो वन्द्यो वरिष्ठो वज्रवर्मभृत् वेदवेद्यो वेदरूपो वेदवेदान्तवित्तमः वेदार्थविद्वेदजो निर्वेदाङ्गो वेदसंस्तुतः वैकुण्ठवल्लभो वर्ष्यो वैश्वानरविलोचनः समस्तभुवनम् व्यापी समृद्धिः सततोदितः सूक्ष्मात् सूक्ष्मतरः सूर्यः सूक्ष्मस्थूलत्ववर्जितः जह्नुकन्याधरो जन्मजरा मृत्युनिवारकः शूरसेनः शुभाकारः शुभ्रमूर्तिः शुचिस्मितः अनर्घरत्नखचितकिरीटो निकटे स्थितः सुधारूपः सुराध्यक्षः शुभ्रो सुखगणः सुधीः भद्रो भद्रप्रदो भद्रवाहनो भक्तवत्सलः धगणेत्तहरो भर्गो भवद्नो भक्तिमन्निधिः अरुणः शरणः शर्वः शरण्यः शर्मदः शिवः पवित्रः परमोदारः परमापन्निवारकः सनातनः समः सत्यः सत्यवादी समृद्धितः धन्वी धनाधिपो धन्यो धर्मगोक्ताधराधिपः
तरुणस्तारकस्ताम्रस्तरिष्णस्तत्त्वबोधकः राजराजेश्वरो रम्यो रात्रिञ्चरविनाशनः गह्वरेष्ठो गणाधीशो गणेशो गतिवर्जितः पतञ्जलिप्राणनाथः परापरविवर्जितः परमात्मा परञ्ज्योतिः परमेष्ठी परात्परः नारसिंहो नगाध्यक्षो नादान्तो नादवर्जितः नमदानन्ददो नम्यो नगराजनिकेतनः दैव्योऽभिषक्प्रमाणज्ञो ब्रह्मण्यो ब्राह्मणात्मकः कृताकृतः कृशः कृष्णः शान्तिदः शरभाकृतिः ब्रह्मविद्याप्रदो ब्रह्म बृहद्गर्भो बृहस्पतिः सद्यो जातः सदाराध्यः सामगः सामसंस्तुतः अघोरोद्भुतचारित्र आनन्दवपुरगणीः सर्वविद्यानामीशान ईश्वरानामधीश्वरः सर्वार्थः सर्वधातुष्टः सर्वशास्त्रार्थसम्मतः सर्वज्ञः सर्वदस्थाणुः सर्वेशः समरप्रियः जनार्दनो जगत्स्वामी जन्मकर्मनिवारकः मोचको मोहविच्छेत्ता मोदनीयो महाप्रभुः युक्तकेशो विविशदो विश्वक्सेनो विशोधकः सहस्राक्षः सहस्राङ्घ्रिः सहस्रवदनाम्बुजः सहस्राक्षार्चितः सम्राट् सम्भ्राता सम्पदालयः बभ्रुर्बहुविधातारो बलप्रमथनो बली मनोभर्ता मनोगम्यो मननैकपरायणः उदासीन उपद्रष्टा मौनगम्यो मुनीश्वरः अमानी मदनो मन्युरमानो मानदो मनुः यशस्वी यजमानात्मा यज्ञभुग्यजनप्रियः मेढुष्टमो मृगधरो मृकण्डुतनयप्रियः पुरुहूतः पुरद्देशी पुरत्रजविहारवान् पुण्यः पुमान् पुरुषयः पूषा पूर्णः पुरातनः शयानश्चन्तमश्चान्तश्चासकश्चामलाप्रियः भावज्ञो बन्धविच्छेत्ता भावातीतो भयङ्करः मनीषी मनुजाधीशो मिथ्या प्रत्ययनाशयः निरञ्जनो नित्यशुद्धो नित्यबुद्धो निराश्रयः निर्विकल्पो निरालम्बो निर्विकारो निरामयः निरङ्कुशो निराधारो निरपायो निरत्यजः गुहाशयो गुणातीतो गुरुमूर्तिर्गुहप्रियः प्रमाणः प्रणवः प्राज्ञः प्राणदः प्राणनायकः सूत्रात्मा सुलभः स्वच्छः सूदरः सुन्दराननः कपालमालालङ्कारः कालान्तकवपुर्धरः दुराराध्यो दुराधर्षो दुष्टदूरो दुरासदः दुर्विज्ञेयो दुराचारनाशनो दुर्मदान्तकः सर्वेश्वरः सर्वसाक्षी सर्वात्मा साक्षिवर्जितः सर्वद्वन्द्वक्षयकरः सर्वापद्दिनिवारकः सर्वप्रियतमः सर्वदारिद्र्यक्लेशनाशनः द्रष्टादर्शयितादान्तो दक्षिणामूर्तिरूपभृति दक्षाध्वरहरो दक्षो दहरस्थो दजानिधिः समदृष्टिः सत्यकामः सनकादिमुनिस्तुतः पतिः पञ्चत्वनिर्मुक्तः पञ्चकृत्यपरायणः पञ्चयज्ञप्रियः पञ्चप्राणाधिपतिरव्ययः पञ्चभूतप्रभुः पञ्चपूजासन्तुष्टमानसः विघ्नेश्वरो विघ्नहन्ता शक्तिपाणिश्वरोद्भवः गूढो गुह्यतमो गोप्यो गोरक्षिगणसेवितः सुव्रतः सत्यसङ्कल्पः स्वसंवेद्यः सुखावहः योगगम्यो योगनिष्ठो योगानन्दो युधिष्ठिरः तत्त्वावबोधस्तत्तेशस्तत्त्वभावस्तपोनिधिः अक्षरस्त्रक्षरस्त्रक्षः पक्षपातविवर्जितः माणिभद्रार्चितो मान्यो मायावी मान्त्रिको महान् कुठारभृत्कुलाद्वीशः कुञ्चितैकपदाम्बुजः यक्षराज्यज्ञफलदो यज्ञमूर्तिर्यशस्करः सिद्धेशः सिद्धजनकः सिद्धान्तः सिद्धवैभवः रविमण्डलमध्यस्थो रजो गुणविवर्जितः वह्निमण्डलमध्यस्थो वर्षीयान् वरुणेश्वरः सोममण्डलमध्यस्थः सोमः सौम्यः सुहृद्वरः दक्षिणाग्निर्गार्हपत्यो दमनो दानवन्तकः चतुर्वक्त्रश्चक्रधरः पञ्चवक्त्रः परन्तपः विश्वस्यायतनो वर्यो वन्दारुजनवत्सलः गायत्रीवल्लभो गार्ग्यो गायकानुगृहोन्मुखः अनन्तरूप एकात्मा स्वस्तरुर्व्याहृतिस्वधा स्वाहारूपो वसुमना वटुकः क्षेत्रपालकः श्राव्यः शत्रुहरः शूली श्रुतिस्मृतिविधायकः अप्रमेयो प्रतिरथः प्रद्युम्नः प्रमथेश्वरः अनुत्तमोऽनुदासीनो मुक्तिदो मुदिताननः ऊर्ध्वरेता ऊर्ध्वपादः प्रौढनर्तालम्पटः महामायो महाग्रासो महावीर्यो महाभुजः
महानन्दो महास्कन्धो महेन्द्रो महसान्निधिः भ्राजिष्णुर्भावनागम्यो भ्रान्तिज्ञानविनाशनः महर्धिर्महिमाधारो महासेन गुरुर्महा सर्वभृत्सर्गः सर्वहृत्कोशसंस्थितः दीर्घपिङ्गजटाजोटो दीर्घबाहुर्दिगम्बरः सम्यद्वामः संयमेन्द्रः संशयच्छित्सहस्रदृक् हेतुदृष्टान्तनिर्मुक्तो हेतुर्हेरम्बजन्मभूः हेलाविनिर्मितजगद्धेमश्वश्व हिरण्मजः सकरुद्विभातः संवेत्ता सदसत्कोटिवर्जितः स्वात्मस्थस्वायुधस्वामी स्वानन्यस्वांशिताखिलः रातिर्दातिश्चतुष्पादस्वात्मबन्धहरस्वभूः वशीवरेण्यो विततो वज्रभृद्वरुणात्मकः चैतन्यम् चिच्छिदद्वैतश्चिन्मात्रश्चित्सभाधिपः भूमा भूतपतिर्भाव्यो भूर्भुवो व्याहृतिः प्रियः वाच्यवाचकनिर्मुक्तो वागीशो वागगोचरः वेदान्तकृत्तुरिजपादो वैद्युतः सुकृतोद्भवः अशुभक्षयगृज्योतिरनाकाशो विलेपकः आप्तकामोऽनुमन्तात्मा कामो भिन्नो नरोहरः अस्नेहः सङ्गनिर्मुक्तो ह्रस्वो दीर्घो विशेषकः स्वच्छन्दस्वच्छसंवित्तिरन्वेष्टव्यो श्रुतोऽमृतः अपरोक्षो वृणोलिङ्गो विद्वेष्टा प्रेमसागरः ज्ञानलिङ्गो गतिर्ज्ञानी ज्ञानगम्योपभासकः शुद्धस्फटिकसङ्काशः कृतिप्रस्तुतवैभवः हिरण्यबाहुः सेनानी हरिकेशो दिशाम्पतिः सस्मिञ्जरः पशुपतिस्तुषीमानद्धनाम् पतिः बभ्रुशो भगवान् भव्यो विव्याधी विगतज्जरः अन्नानाम् पतिरत्युग्रो हरित्केशोद्वजाकृतिः पुष्टानाम् पतिरव्यग्रो भवहेतर्जगत्पतिः आततावी महारुद्रः क्षेत्राणाम् पतिरक्षयः सूतः सदस्पतिः सूरिरहन्त्यो वनपोवरः रोहितस्थपतिर्वृक्षपतिर्मन्त्री सुवाणिजः कक्षाधिपो भुवन्तीशो भवाख्यो वारिवस्कृतः ओषधीशः सतामीश उच्चैर्घोषो विभीषणः पत्तीनामदिवः कृत्स्नवीतो धावन् ससत्त्वपः सहमानस्तत्यधर्मानि व्याधीनयमो यमः आम्याधिपतिरादित्यः ककुभक्तालकोविदः निषङ्गेषु धिमानिन्द्रस्तस्कराणामधीश्वरः निचेरुकः परिचरोरण्यानाम् पतिरद्भुतः सृगावीमुष्णताम् नाथः पञ्चाशद्वर्णरूपभृते नक्तञ्चरः कदन्तानाम् पतिर्गिरिचरो गुरुः कुलञ्चानाम् पतिः कूप्यो धन्वावीधनदादिपः आतन्वानश्यतानन्दो वृत्सो वृत्सपतिस्सुरः प्रातो व्रातपतिर्विप्रो वरेजान् क्षुल्लकः क्षमी बिल्मीवरोची दुन्दुभ्य आहनन्यः प्रमर्शकः धृष्णुर्दूतस्तीक्ष्णदंष्ट्रः सुधन्वा सुलभः सुखी श्रुत्यः पथ्यः स्वतन्त्रस्थः काट्यो नीत्यः करोटिभृति सूद्यः सरस्यो वैशन्तो नाद्यो वट्यः प्रवर्षजः विद्युत्यो विशदो मेघ्यो रेष्म्यो वास्तुपो वसुः अग्रे वधोग्रे सम्पूज्यो हन्तातारो मयो भवः मयस्करो मातीर्थ्यः कूल्यः पार्यः पदात्मकः शङ्गः प्रदर्णो वार्यः फेन्यश्यष्टः प्रवाहजः मुनिरातार्य आलाद्यस्य गत्यः किम् शिलाभितः कुलस्तिः क्षेणो गृह्यो गोष्ठ्यो गोपरिपालकः शुष्क्यो हरित्यो लोप्याख्यः सूर्म्यः पर्ण्योणिमादिभूः पर्णशब्दः प्रत्यगात्मा प्रसन्नः परमोन्नदः शीघ्र्यशीभ्य आनन्दः क्षयद्वीरः क्षराक्षरः पाशिपातकसंहर्ता तीक्ष्णेषु स्तिमिरापहः वराभयप्रदो ब्रह्मपुच्छो ब्रह्मविदाम्बरः ब्रह्मविद्या गुरुर्गुह्यो गुह्यकैः समभीष्टुतः कृतान्तकृत्रिजाधारः कृतीकृपणरक्षकः नैष्कर्म्यदो नवरसस्त्रिस्थः त्रिपुरभैरवः त्रिमातृकस्त्रिवृद्रूपस्त्रितीयः त्रिपुणातिकः त्रिधामातृजगद्धेतुस्त्रिकर्ता त्रिजगूर्ध्वकः प्रपञ्चोपशमो नाम रूपद्वयवर्जितः प्रकृतेशः प्रतिष्ठाता प्रभवः तमसः पथि सुनिश्चितार्थो राब्धान्तस्तत्त्वमर्थस्तपोनिधिः हितः प्रमाता प्राग्वर्ती सर्वोपनिषदाश्रयः विशृङ्खलो वियद्धेतुर्विषमो विद्रमप्रभः अखण्डबोधो खण्डात्मा घण्टामण्डलमण्डितः अनन्तशक्तिराचार्यः पुष्करः सर्वपूर्णः पुरजित्पूर्वजः पुष्पः सः पुण्यफलप्रदः ध्यानगम्योऽध्यातृरूपो धेयो धर्मविदाम्बरः अवशस्वशस्थानुरन्तर्यामी शतक्रतुः कूटस्थः कूर्मपीठस्थः कूष्माण्डग्रहमोचकः
कूलङ्कषकृपासन्धः कुशले कुङ्कुमेश्वरः गदाधरो गणस्वामी गिरिष्ठस्तोमरायुधः यवनो जगदाधारो जमदग्निर्जराहरः जटाधरो मृताधारो मृतांशुरमृतोद्भवः विद्वत्तमो विदूरस्थो विश्रमो वेदनामयः चतुर्भुजः शततनुः शमिताखिलकौतुकः औषट्कारो वषट्कारो हुङ्कारः फट्करः पटुः ब्रह्मिष्ठो ब्रह्मसूत्रार्थो ब्रह्मज्ञो ब्रह्मचेतनः गायको गरुडारूढो गजासुरविमर्दनः गर्वितो गगनावासो ग्रन्थित्रयविभेदनः भूतमुक्ताविलेतन्तुर्भूतपूर्वो भुजङ्गभृते अतर्क्यस्तु करः सारस्तत्तामात्रः सदाशिवः शक्तिपादकरः शक्तः शाश्वतश्रेयसान्निधिः अजीर्णः सुकुमारोऽन्यः पारदर्शी पुरन्दरः अनावरणविज्ञानो निर्विभागो विभावसुः विज्ञानमात्रो विरजा विरामो विविधाश्रजः विदग्धमुग्धवेषाढ्यो विश्वातीतो विशोकदः मायानाट्यविनोदज्ञो मायानटनशिक्षकः मायानाटककृन्मायी मायाजन्त्रविमोचकः वृद्धिक्षयवनिर्मुक्तो विद्योतो विश्ववञ्चकः कालात्मा कालिकानाथः कार्कोटकविभूषणः षडूर्मरहितस्तव्यः षड्गुणैश्वर्यदायकः षडाधारगतः साङ्ख्यः षडक्षरसमाश्रजः अनिर्देश्यो निलोकम्यो वित्रिजो मोहवैभवः हेयादेजविनिर्मुक्तो हेलाकलितताण्डवः अपर्यन्तो परिच्छेद्यो गोचरो रुग्मोचकः निरंशो निगमानन्दो निरानन्दो निदानभूः आदिभूतो महाभूतस्वेच्छाकलितविग्रहः निस्पन्दः प्रत्यजानन्दो निर्निमेषो निरन्तरः प्रबुद्धो परमोदारः परमानन्दसागरः संवित्सारः कलापूर्णः सुरासुरनमस्कृतः निर्वाणदो निर्वतिस्थो निर्वीरो निरुपाधिकः आभास्वरः परम् तत्त्वमादिमः पेशलः कविः संसान्तसर्वसङ्कल्पः संसदीशः सदोदितः भावाभावविनिर्मुक्तो भारूपो भावितो भरः सर्वातीतः सारतरः साम्बः सारस्वतप्रदः सर्वकृत्सर्वहृत् सर्वमजः सत्त्वावलम्बकः केवलः केशवः केळीकरः केवलनायकः इच्छानिच्छाविरहितो विहारी वीर्यवर्धनः विजिघत्सो विगदभीर्विपिपासो विभावनः विश्रान्तिभोर्विवसनो विघ्नहर्ता विबोधकः वीरप्रियो वीतभजो विन्ध्यदर्पविनाशनः वेतालनटनप्रीतो वेतण्डत्वकृताम्बरः वेलातिलङ्घितरुणो विलासी विक्रमोन्नतः वैराग्यशैवधरविश्वभोक्ता सर्वोर्ध्वसंस्थितः महाकर्ता महाभोक्ता महासंयन्मजो मधु मनोवचोभिरग्राह्यो महाबिलकृतालयः अनहङ्कृतिरच्छेद्यस्वानन्दैकघनाकृतिः संवर्ताग्निधरः सर्वान्तरस्थः सर्वदुर्ग्रहः सम्पन्नः सङ्क्रमः सन्त्री सन्दोग्धा सकलोर्जितः सम्प्रवृद्धः सन्निकृष्टः सम्यमृष्टः समग्रदृगे संयमस्थः संहृदिस्थः सम्प्रविष्टः समुत्सुकः सम्प्रहृष्टः सन्निविष्टः संस्पष्टः सम्प्रमर्दनः सूत्रभूतः स्वप्रकाशः समशीलस्तदादयः सत्त्वसंस्थः सुषुप्तिस्थः सुकल्पः सत्स्वरूपकः सङ्कल्पोल्लासनिर्मुक्तः समनीरागचेतनः आदित्यवर्णः सञ्ज्योतिः सम्यग्दर्शनतत्परः महातात्पर्यनिलयः प्रत्यग्ब्रह्मैक्यनिश्चयः प्रपञ्चोल्लासनिर्मुक्तः प्रत्यक्षः प्रतिभात्मकः प्रवेगः प्रमदार्धाङ्गः प्रार्थनपरायणः योगयोनिर्यथाभूतो यक्षगन्धर्ववन्दितः जटिलश्चटुलापाङ्गो महानटनलम्पटः पाटलांशः पटुतरः पारिजातद्रुमूलकः पापाटवे बृहद्भानुर्भानुमत्कोटिकोटिभः कोटिकन्दर्पसौभाग्यसुन्दरो मधुरस्मितः लास्यामृताब्धिलहरी पूर्णेन्दुः पुण्यगोचरः रुद्राक्षस्रङ्मजाकल्पः कल्हारकिरणद्युतिः अमूल्यमणिसम्भास्वत्फणीन्दरकरकङ्कणः चिच्छद्विलोचनानन्दकन्दलः कुन्दपान्दरः अगम्यमहिमाम्बोधिरनोपम्येशोनिधिः चिदानन्दनटाधीशच्चित्केवलवपुर्धरः चितेकरससम्पूर्णः श्रीशिवः श्रीमहेश्वरः ओम्।